वेङ्कटेशो वासुदेवः प्रद्युम्नोऽमितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः।